मीषारो भगवत् पराचीना मुखाकृते सहस्राणि सहस्र ये रुद्रा अधिभूम्याः तेषां सहस्रयो जने वदन्वानि तन्मसे अस्मिन् तरिक्षे भवा अधे नीलग्रे शर्वा अजः क्षमाचराः नेलग्रे रुद्रा उपश्रिताः हे वृक्षेषु स्वस्मिन् चरा नेलग्रे विलोहिताः हे भूता नामधिपतयो विशिकास कपर्तिनः ये अन्येषु विभिद्यन्ते पात्रेषु पिपतो जनान पताम्बधि पतिरक्षय ऐलभृदा ये तीर्थानि प्रचरन्ति शृगावन्तो नि शङ्गिणः य एतावन्तश्च भूयाघुंसश्च दिशो रुद्रावित स्थिरे तेषा वदन्